नमस्काराः मित्राणि। सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे अद्य 8सप्तत्यधिकशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे भ्रियभरणे इति धातोः रूपाणि आशीर्लिङि उच्यमानानि एव आसन्। तत्रैव मध्ये विरामः सञ्जातः। तत्र ऋङ्-शयग्-लिङ्-छु इति सूत्रव्याख्यानपूर्वकं परस्मैपदरूपाणि उक्तानि भ्रियात्, भ्रियास्तां, भ्रियासुः इत्यादीनि। इदानीम् अग्रे आत्मनेपदरूपाणि वक्तव्यानि। भ्रीधातोः आशिषि लिङ् लोटौ इति आशिषि अर्थे लिङि लकारे आशीर्लिङि, आत्मनेपदे प्रथमपुरुषैकवचने तादेशे तस्य आर्धातुकत्वात् शबभावे लिङः सीयुट् इति सूत्रेण प्रत्ययस्य सीयुडागमे शुट् तिथोः इति सुडागमे भ्री सीय स त इति रूपे जाते यकारस्य लोपो व्योर्वलि इति लोपे भ्री सीस्त अत्र भ्री इति धातोः इगन्तस्य सार्वधातुकार्धातुकयोः इति गुणादेशे प्राप्ते तन्निषेधाय पूर्वं झलादेर्लिङः कित्वं विधेयम्। तदर्थं कित्वविधानाय सूत्रम् उपन्यस्यते उश्च इति। अनेन सूत्रेण कित् संज्ञा विधीयते। सूत्रेऽस्मिन् पदद्वयम् उहु इति एकं पदं, च इति पृथक् पदम्। उहु इत्यत्र रडि इति प्रातिपदिकात् क्या विभक्तिः वर्तते? पंचम्येकवचनम्। उरणरपरः इति सूत्रे उह इत्यत्र षष्ठ्येकवचनं वर्तते। पंचम्येकवचने अपि षष्ठ्येकवचने अपि समानं रूपं भवति उह। उह इत्यस्य अर्थः अस्ति ऋडिवर्णात्। ऋवर्णात् परः कः उच्यते? परौ झलादि लिङ् तङ् परः सिच्च इत्येतौ। एतौ ऋवर्णात् परौ स्तः चेत् अयमर्थः कुतः आगतः? झलादि लिङ् तङ् परः सिच्च इति। तदर्थम् अनुवर्तनीयानि पदानि लिङ्सिचावात्मनेपदेषु इति सूत्रम् अनुवर्तनीयम्। इको झल् इति सूत्रात् झल् इति पदम् अनुवर्तनीयम्। अतः सूत्रस्य अर्थो भवति ऋवर्णात् परः यः झलादिः लिङ् इडागमा भावे आत्मनेपदे स्युडागम विशिष्टः झलादि भवति। भ्री धातुः अनिट् वर्तते, इडागमो नास्ति। अतः स्युडागम सहितः यः लिङ्गादेशः सः झलादिरस्ति। किञ्च ऋवर्णात्
भ्री इति धातौ ऋवर्णः वर्तते, तस्मात् परः वर्तते। एवमेव ऋवर्णात् परः यः सिच् स चेत् आत्मनेपद परः। लिंग सिचावात्मने पदेषु इति सूत्रे आत्मनेपदेषु इत्युक्त्या आत्मनेपदं परम यस्मात् तादृशः यः झलादिः सिच् अर्थात इडागम रहितः सिच्। तस्य किं भवति? कित्वं भवति, कित् संज्ञा भवति अनेन सूत्रेण। एतौ कितौ भवतः, एतौ कौ ऋवर्णात् परौ यौ झलादि लिंग आत्मनेपद परः सिच्च इति एतौ कितौ भवतः। अत्र भृडि इत्यत्र यः ऋकारः तस्मात् परः यः झलादिः लिंग सिस्त इति तस्य कित् संज्ञा जाता, कित्वात् किंगिति च इति गुण निषेध हो जाता। अतः आत्मनेपदे आशीर्लिंगी गुणो न प्रवर्तते। भ्रीशिष्ट इत्यत्र स्यूटः सकारस्य षत्वं ततः सुटः सकारस्यापि षत्वं किं रूपं जायते? भ्रीशिष्ट इति तद्रूपम् उल्लिखितम् आचार्येण भ्रीशिष्ट इति। अग्रे आशीर्लिंगी आत्मनेपदे अन्यानि रूपाणि भृषीयास्तां भृषीरन् भृषीष्ठाः भृषीयास्थां भृषीढ्वं भृषीय भृषीवहि भृषीमहि। एवं आशीर्लिंगी आत्मनेपदे अपि सर्वाणि रूपाणि उक्तानि। अग्रे लुङि लकारे, लुङि लकारे परस्मैपदे सिचः इण निषेधे एकाच उपदेशेन उदात्तात् इति सूत्रेण धातोः ऋकारस्य गुणं बाधित्वा वृद्धिर्भवति। सार्वधातुक अर्धातुकयोः इति सिचि आर्धातुके परतः गुणादेशे प्राप्ते तम गुणं बाधित्वा सिचि वृद्धिः परस्मैपदेषु। परस्मैपद परकः सिच वर्तते, तस्मिन् सिचि परे धातोः ऋकारस्य स्थाने वृद्धिः उरण रपरः इति रपणेन आर् आदेशो भवति। ऋकारस्य आर् आदेशे अ भार स ईत तिपः इकारस्य लोपे तकारस्य अप्रिक्तस्य ईडागमे अभार स ईत सिचः सकारस्य षत्वे मूर्धन्यादेशे रूपं भवति अभार्षीत्। एवमेव अग्रे अभार्ष्टाम् अभार्षुः अभार्षीः अभार्ष्टम् अभार्ष्ट अभार्षम् अभार्ष्व अभार्ष्मा। परस्मैपदे एतानि रूपाणि। इदानीम् आत्मनेपदे भ्रीधातोः लुङि लकारे अडागमे लुङः स्थाने प्रथम पुरुषैकवचने आत्मनेपदे तादेशे चिलिलुङि इति चिलौ चिलेः सिच् इति सिजादेशे अभ्री स त सिचः प्राप्तस्य इडागमस्य एकाच उपदेशेन उदात्तात् इति निषेधे अत्रापि सिचि परतः ऋकारस्य गुणे प्राप्ते सार्वधातुक अर्धातुकयोः इति अर्धातुके सिचि परतः धातोः इगन्तस्य ऋकारस्य गुणः प्राप्तः। तस्य गुणस्य निषेधाय अत्रापि कित्वं विधेयम् उश्च इति। ऋवर्णात् परः अत्र आत्मनेपद परः झलादिः सिच् वर्तते। तस्मिन् परे तस्य सिचः कित्वात् तस्मिन् किति प्रत्यये परतः किंति च इति गुणनिषेधे
अभ्रीसत इति रूपम् अस्ति। अत्र सिचः सकारस्य लोपाय सूत्रम् उपन्यसनीयम्। तत् सूत्रम् उपन्यस्तं किमस्ति? ह्रस्वादङ्गात्। अत्र सूत्रे पदद्वयं वर्तते, ह्रस्वात् अंगात् उभे अपि पदे पंचम्येकवचनान्ते। तेन सूत्रस्य अर्थः कः भवति? उच्यते सिचो लोपः स्यात् झलि। ह्रस्वान्तात् अंगात् परस्य सिचः लोपो भवति झलि परतः। झलि इति पदं तु झलो झलि इति सूत्रात् अनुवृत्तम्। लोपः इति पदं संयोगान्तस्य लोपः इति सूत्रात् आगतम्। सिचः इति पदं कुतः आगतम्? भाष्ये सूत्र व्याख्यानात् सिचः लोपो भवति अनेन सूत्रेण इति भगवता भाष्यकृता तथैव व्याख्यातमस्ति। अतः भाष्य व्याख्यानानुसारं सिचो लोपः इति अर्थो विवृतः। तत्र भवता कौमुदी कृता। तर्हि सूत्रस्य अर्थः जातः ह्रस्वान्तात् अंगात् परस्य सिचो लोपः स्यात् झलि परतः। अत्र अभ्रीसत इत्यत्र झल वर्तते तकारः, तस्मिन् परे यः सिच वर्तते तस्य सिचः अनेन लोपो भवति। यतोहि ह्रस्वान्तम् अंगं वर्तते अभ्री इति, ऋकारः ह्रस्वः वर्तते, तदन्तम् अंगम् अस्ति अभ्री, अडागमस्तु अंगस्यैव अवयवः। तस्मात् परः सिच वर्तते, सिचः परः झल वर्तते तकारः। अतः सिचो लोपो भवति। सिज लोपे कृते रूपं भवति अभृत। अयं लोपः झलि परतः प्रवर्तते। झल वर्तते कस्मिन् कस्मिन् प्रत्यये? प्रथम पुरुषैक वचने त प्रत्यये, मध्यम पुरुषैक वचने थासी प्रत्यये, मध्यम पुरुष बहुवचने ध्वमि प्रत्यये। एषु प्रत्ययेषु भविष्यति सिचः सकारस्य लोपः। अन्यत्र आतामादिषु परेषु सिचो लोपो न भवति। तत्र वर्णसम्मेलने रूपाणि सिद्ध्यन्ति। तेन लुङि लकारे आत्मनेपदे रूपाणि संजातानि अभृत, अभृशाताम्, अभृशत, अभृथाः, अभृशाथाम्, अभृढ्वम्, अभृषि, अभृष्वहि, अभृष्महि। एवं लुङि लकारे द्वयोः पदयोः रूपाणि उक्तानि। अग्रे लृङि लकारे यथा लृटि लकारे यस्य इदागमो भवति ऋद्धनोः स्ये इति सूत्रेण, तथैव लृङि लकारे अपि उभयोरपि पदयोः इदागमे कृते रूपाणि सिद्ध्यन्ति। परस्मैपदे अभरिष्यत्, अभरिष्यताम्, अभरिष्यन्, अभरिष्यः, अभरिष्यतम्, अभरिष्यत, अभरिष्यम्, अभरिष्याव, अभरिष्यामः। आत्मनेपदे अभरिष्यत, अभरिष्येताम्, अभरिष्यन्त, अभरिष्यथाः, अभरिष्येथाम्, अभरिष्यध्वम्, अभरिष्ये, अभरिष्यावहि, अभरिष्यामहि। ग्रंथे अभार्षित इति लुङि परस्मैपदे रूपम् उक्तम्। अभार्ष्टाम् इति द्विवचने अभार्षुः परस्मैपदे एव प्रथम पुरुषे त्रीणि रूपाणि उक्तानि। ततः ह्रस्वादङ्गात् इति सूत्रं व्याख्याय आत्मने पदस्य रूपाणि उक्तानि। अभृत इति
एकवचने अभृशाताम इति द्विवचने द्वे रूपे उक्ते। अग्रे अभरिष्यत् दृङि लकारे एकम रूपम उक्तम। एवं प्रकारेण भ्रीभरणे इति धातोः सर्वाणि रूपाणि साधयित्वा निगदितानि। अग्रे वर्तते धातुः ह्रीहरणे। हरणे अर्थे ह्री धातुः वर्तते। ह्री धातोः एव लुटि हरणम् इति रूपं जायते। हरणम् अपहरणम् अपि भवति, संहरणम् अपि भवति, विहरणं विहारः अपि भवति, परिहरणं परिहारः परित्यागोऽपि भवति, उपहरणम् उपहारः उपहारप्रदानं समर्पणम् अपि भवति, संहारः विनाशोऽपि भवति, आहारः आङ्पूर्वकस्य भोजनम् अपि भवति। कारिका स्मर्यते उपसर्गेण धात्वर्थो बलादन्यत्र नीयते। प्रहाराहार संहार विहार परिहारवत्। शिवसूत्रेण प्रत्याहाराः साध्यन्ते, तत्रापि अयं ह्री धातुः प्रति आङ् इति द्वाभ्याम् उपसर्गाभ्यां परः ह्री धातुः वर्तते। ह्री धातोः घञ् हारः आङ् पूर्वकात् आहारः प्रत्याङ् पूर्वकात् प्रत्याहारः। प्रत्याहरणं प्रत्याहारः। प्रत्याहारः संक्षेपणं प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः यत्र स प्रत्याहारः। तिङ् तङ् इत्यादयः अपि प्रत्याहाराः सन्ति। योगस्य अष्टसु अंगेषु एकं पंचमम् अंगं भवति प्रत्याहारः। यम नियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः अष्टौ अंगानि। अध्याहारोऽपि भवति। अधि आङ् इत्याभ्याम् उपसर्गाभ्यां परात् पर ह्री धातोः घञ् प्रत्यये अध्याहारो भवति। अध्याहरणं नाम अध्याहारो नाम वाक्यार्थपूर्त्यै शब्दस्य अनुवर्तनं वा आक्षेपो वा उपरितः योजनं वा अध्याहारो भवति। अनुवृत्त्या अर्थाः पूर्यन्ते। यत्र अनुवृत्तिरपि नास्ति तत्र उपरितः आक्षेपः क्रियते। आक्षिप्यन्ते शब्दाः। एवं समाहारोऽपि भवति। समाहारः स्वरितः सम् आङ् इति उपसर्गाभ्यां परः ह्री धातुः तस्मात् घञ् समाहारः। समाहरणं समाहारः। समूहनम् एकत्रीकरणं संगमनं समाहारो भवति। उदात्तत्वानुदात्तत्वे वर्णधर्मौ समाह्रियेते यस्मिन् सोच स्वरित संज्ञो भवति। एवं अतएव उक्तं धातवः अनेकार्थाः भवन्ति। उद्धारोऽपि भवति। उत्पूर्वकात् ध्री धातोरपि भवति उद्धारः। उत्पूर्वकात् ह्री धातोरपि भवति उद्धारः। ह्री धातोः हारः उद् इति उपसर्गयोगे उद् इति दकारात् परस्य हकारस्य किं भवति? कथं भवति? केन सूत्रेण? कः आदेशो भवति? वाग्घरिः यथा जयोहोन्यतरस्यां जयः परस्य हस्य किं भवति?
पूर्व सवर्ण। तो पूर्व यह दकार तत्सवर्ण कः भवति धकार संभारस्य नादस्य घोषस्य हस्य महाप्राणस्य हस्य तादृशो वर्गचतुर्थः। भागघरि इत्यत्र वर्गचतुर्थः घकारः, अत्र वर्गचतुर्थः धकारः उद्धारः उद्धरणं मामुद्धर कृपानिधे भो राम मामुद्धर। उद्धरणं विच्छेदनम् अपि भवति। प्रसिद्धा सूक्तिरस्ति भास्वानुदेश्यति हसिष्यति पंकजश्रीः इत्थं विचिन्तयति कोशगते द्विरेफे हा हन्त हन्त नलिनीं गज उज्जहार। लिटि लकारे जहार इत्यत्र उद इति उपसर्गयोगे उज्जहार गजः नलिनीं कमलिनीं उज्जहार। रात्रिर्गमिष्यति भविष्यति सुप्रभातम्। यान्युज्जहार माहेन्द्राद व्यासो व्याकरणार्णवात् अत्रापि उज्जहार इति पदं वर्तते। भवतु एवमेव प्रयोगाः अन्वेषणीयाः। कुत्र कुत्र कस्य कस्य धातोः कीदृशः प्रयोगः वर्तते। न केवलं तिङन्ताः प्रयोगाः अपितु कृदन्ताः अपि प्रयोगाः ऊहनीयाः। दुर्जनः परिहर्तव्यो परिहारः अर्थः दुर्जनः परिहर्तव्यो विद्यया अलङ्कृतोऽपि सन् मणिना भूषितः सर्पः किमसौ न भयङ्करः। परिहर्तव्यः परित्यक्तव्यः दूरीकरणीयः तस्मात् दूरे एव स्थीयताम्। कस्मात् दुर्जनात्। यद्यपि दुर्जनः विद्वान् भवति तथापि तेन सह संगमो न विधेयः संगतिर्न विधेया। दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चांगारः शीतः कृष्णायते करम्। कीदृश्य सूक्तयः सन्ति। भवतु अस्य धातोः बहूनि उदाहरणानि प्रदत्तानि रूपाणाम्। अग्रे रूपाणि वक्तव्यानि। अस्य धातोः हरणं किं भवति इति अर्थः विवृतः स्वयं ग्रन्थकृता। हरणं नाम प्रापणम्। एकस्मात् स्थानात् अन्यत् स्थानं प्रति प्रापणं भवति हरणम्। अजां ग्रामं नयति हरति। हरति इत्यस्य अर्थः प्रापयति। नयति इत्यस्यापि स एव अर्थः। स्वीकारः स्वीकरणम्। अंशं हरति स्वकीयम् अंशं स्वीकरोति गृह्णाति। स्तेयं स्तेयं चौर्यम् अपहरणं धनम् अपहरति चौरः। नाशनं च हरणं नाशनम् अपि भवति। अतएव भगवान् हरः भगवान् हरः हरतीति हरः हरति नाशयति। किं नाशयति? पापानि नाशयति दुःखं नाशयति शोकं नाशयति विपदो नाशयति अनिष्टानि नाशयति संपदः प्रयच्छति कुमतिं नाशयति सुमतिं ददाति। अतएव हरः भगवान् हरः इत्युच्यते। एते अर्थाः भवन्तु। अर्थास्तु विवृताः। रूपाणि तथैव भविष्यन्ति यथा भ्री धातोः सर्वेषु लकारेषु। लटि हरति हरते
लिटि जहार जहरतु जहरुः, जहर्थ जहरथुः जहर, जहार जहर जहरिव जहरिम। अत्र वमयोस्तु क्रादिनियमात् इडागमो भवति, परं थलि इडागमो न भवति। क्रादिनियमात् प्राप्तस्य इडागमस्य अचस्तास्वत्थल्यनिटो नित्यम् इत्यनेन निषेधो भवति। भारद्वाज नियमात् अपि ऋदन्तात् परस्य थलो इडागमो न भवति। ऋदन्तः धातुः वर्तते, अतः थलो इडागमो न भवति, थलः इडागमो न भवति। अन्येषां परस्मैपदे वमयोः आत्मनेपदेषु सर्वेषां बलादीनाम् इडागमो भवति। आत्मनेपदे जहरे जहराते जहरिरे जहरीषे जहराते जहरिढ्वे जहरिध्वे, जहरे जहरिवहे जहरिमहे। लुटि हर्तासि हर्तासे, लिटि हरिष्यति हरिष्यते ऋद्धनोस्य। लोटि हरतु हरताम, लंगी अहरत अहरत, विधिलिंगी हरेत हरेत, आशीर्लिंगी ह्रियात रिंक्षयग्लिंगछु। आत्मनेपदे ह्रिशिष्ट उच्च इति कित्वे गुण निषेधे। लुंगी परस्मैपदे आहारशीत, सिचि वृद्धि परस्मैपदेषु इति वृद्धि। आत्मनेपदे अह्रित ह्रस्वादंगात इति सिजोलोपः, उच्च इति कित्वाद गुण निषेधः। लृङि अहरिष्यत अहरिष्यत। एवं च ह्री धातोः रूपाणि जातानि कानिचन रूपाणि ग्रन्थे लिखितानि जहर्थ इडागम निषेधं दर्शयितुं, जहरिव इडागमं दर्शयितुं क्रादिनियमात्, जहरिषे क्रादिनियमेन इडागमं दर्शयितुं लिखितं। हर्ता इडागमा भावः हरिष्यति ऋद्धनोष्ये इति इडागमः। एवमेव भ्रियं भरणे अस्यापि रूपाणि तथैव भवन्ति, यथा ह्री धातोः ध्रिय ध्रिय धारणे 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 अर्थे ध्रि धातुः, अस्यापि रूपाणि भ्री धातुवत्। लटि धरति धरते, लिटि दधार दध्रतुः दध्रुः, दधर्थ दध्रथुः दध्र, दधार दधर दध्रिव दध्रिम। आत्मनेपदे दध्रे दध्राते दध्रिरे दध्रिषे दध्राते दध्रिड्वे दध्रिद्वे, दध्रे दध्रिवहे दध्रिमहे। लुटि धर्तासि धर्ताशे, लिटि धरिष्यति धरिष्यते, लोटि धरतु धरताम, लंगी अधरत अधरत, विधिलिंगी धरेत धरेत, आशीर्लिंगी ध्रियात ध्रिशिष्ट। उच्च इति कित्वात् गुण निषेधः। लुङि अधारशीत अधृत, एतत् रूपद्वयं लिखितम्, अधारशीत अधृत। लृङि अधरिष्यत अधरिष्यत। णीय प्रापणे णोपदेशः ईत् उभयपदी ईत्वात् उभयपदी वर्तते। णोनः इति णकारस्य नकारः परस्मैपदे लटि नयति नयते, लिटि निनाय निन्यतुः निन्युः, निनयिथ निनेथ। अत्र क्रादिनियमात् नित्यम इडागमे प्राप्ते अचस्तास्वत्थल्यनिटो नित्यम इति निषेधे प्राप्ते तम बाधित्वा भारद्वाज नियमात् विकल्पेन इडागमो भवति। इडागम पक्षे निनयिथ इडागमा भावे निनेथ। एवमेव अन्येषु प्रत्ययेषु तु लिटि लकारे नित्यम इडागमो भवति। निनयिथ निनेथ निन्यथु निन्य निनाय निनय निन्यिव निन्यिम, निन्ये निन्याते निन्यिरे निन्यिषे निन्याते निन्यिड्वे निन्यिद्वे, निन्ये निन्यिवहे निन्यिमहे। लुटि नेतासि नेतासे, लिटि नेष्यति नेष्यते, लोटि नयतु नयताम, लङि अनयत अनयत, विधिलिंगी नयेत नयेत, आशीर्लिंगी नीयात नेशिष्ट। अत्र गुण निषेधो नास्ति, कित्वं नास्ति। लुङि अनैषीत अनेष्ट, लृङि अनेष्यत अनेष्यत। एवं च णीय धातु पर्यन्तं धातूनां रूपाणि उक्तानि, अग्रे परस्मैपदिनो वक्ष्यन्ते। ओम शांति शांति शांति।